अथ कीलकम्। ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमश्चण्डिकाय। मार्कण्डे उवाच। ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः। सोमार्धधारिणे सर्वमेतद्विजानीयमन्त्रणामभिकीलकं सोऽपि क्षेमं वाप्नोति सततं जाप्य तत्परः। सिद्ध्यन्तु चाटनादीनि वस्तूनि सकलान्यापि तेन अस्तु वतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेत सर्वमूचटनादिकं। समग्राण्यपि विसिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। अस्त्रोतं वै चण्डिकायास्तु तच्च गुप्तं चकारसः। समाप्तिर्न च पुण्यस्य तां यथा व निमन्त्रणां सोऽपि क्षेमं वाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्श्यामाष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति न्यायथेषा प्रसीदति। इत्थं रूपेण किलेन महादेवेन किलितं यो निष्किलां विधेयना नित्यं जपति सम्पूटतं स सिद्धि स गणः सोऽपि गन्धर्वो जायते नर। न चैवाप्यतस्तस्य भयं क्वापि ह जायते न अपमृत्युवशं याति मृत्यो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वित् न कुर्वाणो विनश्यति ततो ज्ञातैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभागादि च यत्किञ्चिद् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। स्नेहस्तु जाप्यमाने अस्मिन् अस्त्रोते सम्पत्तिरूचकै भवत्यैव समग्रापि ततः प्रारभ्यमेव ततः। ऐश्वर्यं यत् प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानिः परो मोक्षः अस्तूयते सा न किं जाने। ओम इति देव्याः कीलक स्तोत्रं सम्पूर्णम्।